दशमस्कन्धः अथ 40 40th chapter रागं सारंगा। अक्रूर उवाच नतोऽस्म्यहं त्वाखिल हेतुं नारायणं पुरुषमाद्यमव्ययम् यन्नाभिजातादरविन्दकोशात् ब्रह्मा विरासीत् यत एष लोकः भूस्तोऽयमग्निः पवनः खमादिः अहानजानिः मन इन्द्रियाणि सर्वेन्द्रियार्था विबुधाश्च सर्वे हे तवः ते जगतोऽङ्गभूताः नैते स्वरूपं विदुरात्मनस्ते यजादयो नात्मतया गृहीताः अजोऽनुबद्धस्य गुणैरजाया गुणात् परं वेदनते स्वरूपम् त्वां योगिनो यजन्त्यद्दावः पुरुषमीश्वरं साध्यात्वं साधिभूतं च साधिदैवं च साधवः त्रया च विद्यया केचित् त्वां वै वैतानिका द्विजाः यजन्ते विदतैर्यज्ञैः नानारूपामराख्यया एके त्वाखिल कर्माणि सन्न्यस्योपशमं गताः ज्ञानिनः ज्ञानयज्ञेन यजन्ति ज्ञानविग्रहम् अन्ये च संस्कृतात्मानः विधिना विहितेन ते यजन्ते त्वन्मयास्त्वां मे बहुमूर्त्येकमूर्तिकम् त्वामेवान्ये शिवोक्तेन मार्गेण शिवरूपिणं बहुवाचार्यविभेदेन भगवन् समुपासते सर्व एव यजन्ति त्वां सर्वदेवमहेश्वरम् येऽपि अन्यदेवता भक्ता यद्यपि अन्यद्यः प्रभो यथादिप्रभवा सद्यः पर्जन्या पूरिता प्रभो विशन्ति सर्वतः सिन्धुं तत्त्वत्वां गतयोऽन्ततः सत्त्वं रजस्तमेति भवतः प्रकृतेर्गुणाः तेषु प्राकृता प्रोता ब्रह्मस्थावरादयः तुभ्यं नमस्तेऽस्तु अविशक्ततिष्ठये सर्वात्मने सर्वधियां च साक्षिणे गुणप्रवाहोऽयम् अविद्यया कृतः प्रवर्तते देवनृतिर्यकात्मसो अग्निमुखं ते अवनिः अङ्घ्रिरीक्षणं सूर्यो नभो नाभिरतो दिशश्रुतिः यौकं सुरेन्द्राः तव बाहवोर्णवाः कुक्षिर्मरुत्प्राणबलं प्रकल्पितम् रोमाणि वृक्षौषधयः शिरोरुहामेघा परस्यास्थिनकानि ते त्रयः निमेषनं रात्यहनी प्रजापतिः हे द्रस्तु वृष्टिः तव वीर्यमिष्यते त्वयि अव्ययात्मन् पुरुषे प्रकल्पिताः लोका सपाला बहुजीवसङ्कुलाः यथा जले सञ्जिहते जलौकसोऽपि उद्दुम्बरेवामशका मनोमये यानि यानिह रूपाणि क्रीडनार्थं विपर्षिः तैरामृष्टशुचो लोका मुदा गायन्ति ते यशः कारणमत्स्याय नमः प्रलयाब्धिचराय नमः हयशीष्णे नमः तुभ्यं नमः मधुकैटभमृत्यवे नमः अकूपाराय नमः बृहते नमः मन्दरधारिणे नमः सित्युद्धारविहाराय नमः सूकरमूर्तये नमः अद्भुतसिंहाय नमः ते नमः साधुलोकभयापहाय नमः वामनाय नमः तुभ्यं नमः कान्तत्रिभुवनाय नमः भृगूणापतये नमः तृप्तक्षत्रवणच्छिदे नमः रघुवर्याय नमः रावणान्तकराय नमः वासुदेवाय नमः संकर्षणाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः सात्वतां नमः सात्वतां पतये नमः बुद्धाय नमः शुद्धाय नमः दैत्यदानवमोहिने नमः म्लेच्छप्रायक्षत्रहन्त्रे नमः कल्किरूपिणे नमः भगवन् जीवलोकोऽयं मोहितः तव मायया अहं मेमेति असद्ग्राहो भ्राम्यते कर्मवर्त्मसु अहं च आत्मात्मजागारारात्मस्मृजनादिषु रमामि स्वप्नकल्पेषु मूढः सत्यधिया विभो अनित्यानात्मदुःखेषु विपर्ययमतिर्यकम् द्वन्द्वारामस्तमो विष्टः न जाने त्वात्मनः प्रियं यथा बुधो जलं हित्वा प्रतिच्छन्नं तदुद्भवैः अभ्येते मृगतृष्णावे तद्वत्त्वाहं पराङ्मुखः नोत्सहेऽहं कृपणदेहे कामकर्म हतं मनः रोदं प्रमातिभिश्चाक्षैः क्रियमाणमितस्ततः सोऽहं तवाङ्गुपे गतोऽस्मि सतां दुरापं
तच्चाप्यहं भवदनुग्रहैष मन्ये पुंसो भवेद्यर्हि संसरणापवर्गः त्वयि अब्जनाभसदुपासनया मतिः स्यात् नमो विज्ञाय मात्राय सर्वप्रत्यहेतवे पुरुषेश प्रधानाय ब्रह्मणे अनंत शक्तये नमस्ते वासुदेवाय सर्वभूतक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पूरस्तुतिर्नाम चत्वारिंशोऽध्याय। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।